ரொம்ப பழைய காலம். ரொம்ப பழைய காலம் தான். பழைய காலத்து தான் 3 வருஷமா 4 வருஷமா தான். இப்போ புது காலம் பிறந்திருக்கு. மேல கொஞ்சம் ஒரு நல்லா. அப்போ இது வரைக்கும் லீக். அதான் பாருங்க, அத்தனை தடவை சொல்றேன், ஒரு 10-20 பேராவது கோயில் வாசல்ல நிறைஞ்சிருங்க. நாளைக்கு காலை பாருங்க. அந்த நெவுத்தி, அந்த விளக்கு ஸ்டாண்ட் நெவுத்தி வைக்கிறது கூட ஐயரே தான் நெவுத்தி வைக்க வேண்டியதா இருக்குது. பார்த்தீங்களா, நல்லா புரிஞ்சுக்கிட்டீங்க பாருங்க. 5 வருஷமா புரிஞ்சுக்கிட்டனால தான் படிச்சு படிச்சு நேற்று சொல்லி அனுப்புறேன். இப்பொழுது குடும்ப உயிர் சக்தியாவது திருக்கோணத்தில் எழுந்தலை செய்து கலா நரசிம்மன் என்று சொல்லக்கூடிய விழாவானது இப்பொழுது நடைபெறும். அதனைத் தொடர்ந்து யாகசாலைக்கு அமைக்கப்பட்ட யாகசாலையில் திருக்கோணத்தை எழுந்தலை செய்து அங்க கலச ஸ்தாபனம் செய்யப்பட்டு நாளை அதிகாலை 3:30 மணியளவில் யாக வழிபாடாக நடைபெறும். காலை அதிகாலை 4:30 மணியிலிருந்து 5:20 மணிக்குள் பெருமர பாலஸ்தாபன விழாவாக நடைபெறும். சிவா திருச்சிற்றம்பலம் திரையப்பன். श्रीमद् वल्ली देवसेना समेत कल्याण शिव सुब्रह्मण्य प्रसादात्। अमृतवल्ली समेत नागेश्वर स्वामिनः परिपूर्ण दिव्यानुग्रह प्रसादात्। लक्ष्मी नारायण महाविष्णोः परिपूर्ण अनुग्रह प्रसादात्। अस्य आलये विराजमान्याः देवी देव्याः जगज्जनन्याः जगन्मङ्गलदायिन्याः पराभट्टारिकायाः वामाद्यभिधान नवशक्तिस्वरूपिण्याः ब्राह्म्याद्यभिधान अष्टशक्तिस्वरूपिण्याः इच्छाज्ञानक्रियात्मिकायाः विधिमधुमथनशतमखनिखिलसुरवरपदविधवकरणहरणयन्त्रनियन्त्र स्वतन्त्रस्वान्तसिद्धसङ्कल्पितायाः दुष्टनिग्रहशिष्टपरिपालनार्थं पौनःपुण्येन आविर्भूतायाः उन्दलूर् महामारी अम्बिकायाः परिपूर्ण उन्दलूर् कुलत्तुपालयं महामारी अम्बिकायाः परिपूर्ण दिव्यानुग्रह वरप्रसादाच्च नामनक्षत्रे नामराशौ जातानां जन्मनक्षत्रे जन्मराशौ जातानां सर्वेषां भक्तमहाजनानां क्षेमारोग्यसिद्ध्यर्थं लोककल्याणार्थं। लोककल्याणार्थं सर्वमङ्गलप्राप्त्यर्थं सर्वेषाम् अद्य दिने आरम्भित श्वः करिष्यमान ध्वजस्तम्भ बालस्थापन पूजाकर्मणि उद्दिश्य धनधान्य शरीरोपकारीणां क्षेमारोग्यसिद्ध्यर्थं ग्रामक्षेमार्थं लोकक्षेमार्थं ग्रामे विद्यमान अमृतवल्ली अम्बिका समेत नागेश्वर स्वामिनः हरिहरसुत स्वामिनः आलय प्रतिष्ठाष्टमङ्गल कुम्भाभिषेकर्मणि शीघ्रं प्राप्त्यर्थं सर्वमङ्गल प्राप्त्यर्थं सर्वं श्री महामारी कृपया प्राप्त्यर्थं अम्बिकायाः आलये विराजमान पूर्वभागे विराजमान वार्षिक अनुष्ठीयमान संवत्सर महोत्सव महाशान्तिक महामङ्गल कर्मणि उद्दिश्य ध्वजस्तम्भे विद्यमान समस्त दोषपीडा निवृत्त्यर्थं समस्त दोषाणाम् अपनोदनार्थं नूतन ध्वजस्तम्भ प्रतिष्ठा वैभवार्थं बालस्थापन पूजां करिष्ये। तदङ्गं निर्विघ्नेन परिसमाप्त्यर्थं विघ्नेश्वर प्रार्थनां करिष्ये। वन्दे महागणपतिं मदनारिसूनुं वामोदसंस्थवनिता भुजवेष्टिताङ्गं वल्लीशपूर्वजमभीष्टतमाश्रितानां वाणीपतिप्रमुखदेवगणार्चिताङ्घ्रिं திருவாக்கும் செய்கருவும் கைகூட்டும் எங்கள் பெருவாக்கும் பீடும் பெருக்கும் உருவாக்கும் வானோரும் ஆனை முகத்தாரே காதலால் பூர்வகங்கை மகாகணபதே நமः மானசிக பிரார்த்தனான் சமர்ப்பயாமி. अर्घ्यजलेन कुम्भमस्त्रेण प्रोक्ष्य कवचेनावगुण्ठ्य हां अनन्ताय ॐ ह्रीं अनन्ताय नमः, ह्रीं धर्माय नमः, ह्रीं ज्ञानाय नमः, ह्रीं वैराग्याय नमः, ह्रीं ऐश्वर्याय नमः, ह्रीं पद्माय नमः, पद्ममध्ये ध्वजदण्डासनाय नमः, ध्वजदण्डमूर्तये नमः, विद्यादेहाय नमः, ध्वजदण्डाय नमः। यो रुद्रोऽग्नियोऽभ्यो हरिः यो रुद्रो विश्वा भुवना वेह तस्मै रुद्राय नमोऽस्तु। ध्वजदण्डमस्त्रेण प्रोक्ष्य कवचेनावगुण्ठ्य। ओम हरिमाधारहत्रे नमः ह्रीमन्ताय नमः ह्रीमासुकिने नमः ह्रीं नमः ह्रीं कार्कोटकाय नमः ह्रीं शङ्कपालाय नमः ह्रीं गुलिकाय नमः ह्रीं पद्माय नमः ह्रीं महापद्माय नमः ह्रीं अनन्दासनाय नमः ह्रीं धर्माय नमः ह्रीं ज्ञानाय नमः ह्रीं वैराग्याय नमः ह्रीं ऐश्वर्याय नमः ह्रीं अधर्माय नमः ह्रीं अज्ञानाय नमः ह्रीं वैराग्याय नमः ह्रीं अनैश्वर्याय नमः ह्रीं राधाय नमः ह्रीं दामधाय नमः ह्रीं सात्विकाय नमः ह्रीं सिंहासनाय नमः ह्रीं कृतयुगाय नमः ह्रीं त्रेतायुगाय नमः ह्रीं द्वापरयुगाय नमः ह्रीं कलियुगाय नमः ह्रीं अव्यक्ताय नमः ह्रीं नियतये नमः ह्रीं कालाय नमः ह्रीं कलायै नमः ह्रीं केशवाय नमः ह्रीं अधच्छदनाय नमः ह्रीं ऊर्ध्वच्छदनाय नमः ह्रीं योगासनाय नमः ह्रीं गन्धाय नमः ह्रीं बीजाय नमः ह्रीं अंकुराय नमः ह्रीं नालाय नमः ह्रीं कण्टकेभ्यो नमः ह्रीं दलेभ्यो नमः ह्रीं उपदलेभ्यो नमः अन्मूलपीठोपरि केसरेभ्यो नमः ह्रीं कर्णिकाय नमः ह्रीं बीजेभ्यो नमः ह्रीं पद्मासनाय नमः। तदुपरि महामारी स्वरूपिणी ध्वजदण्डदेवतासनाय नमः। महामारी स्वरूपिणी ध्वजदण्डदेवता मूर्तये नमो नमः। न्यासं कृत्वा ॐ ईशानमूर्धाय मायै नमः मूर्धनि ऐं रुद्रहोत्राय गौरी नमः उग्रे अघोरहृदयाय गङ्गाय नमः हृदये हिं भावदेव्याय अम्बिकाय नमः नाभौ हं सत्यवादमूर्तये गणाम्बिकाय नमः पादयोः ॐ शान्तिकराय नमः मूर्धनि ह्रीं शान्तिकराय नमः उग्रे ॐ विद्याकराय नमः हृदये ह्रीं प्रतिष्ठाकराय नमः नाभौ लां निवृत्तिकराय नमः पादयोः ह्रीं ताराय नमः मूर्धनि ह्रीं विद्यायै नमः उग्रे ह्रीं मणिमये नमः हृदये ह्रीं श्रद्धायै नमः गले ह्रीं जरायै नमः बाहौ ह्रीं मेधायै नमः दक्षिणबाहौ ह्रीं स्वधायै नमः दक्षरे ह्रीं स्वस्यै नमः नाभौ ह्रीं वर्मिण्यै नमः योनौ ह्रीं बालिन्यै नमः गुह्ये ह्रीं ज्वालिन्यै नमः वामोरौ ह्रीं कृष्णायै नमः दक्षिणोरौ ह्रीं स्मृत्यै नमः वामदानुनि ह्रीं कामायै नमः दक्षिणानुनि ह्रीं उन्मन्यै नमः वदङ्घायां ह्रीं प्रजायै नमः दक्षिणजङ्घायां ह्रीं चिन्तायै नमः पृष्ठे ह्रीं क्रियायै नमः वामपार्श्वे ह्रीं शान्त्यै नमः दक्षिणपार्श्वे ह्रीं शान्त्यै नमः वामपादे ह्रीं दान्त्यै नमः दक्षिणपादे ह्रीं दयायै नमः वामहस्ते ह्रीं वाराह्यै नमः दक्षिणस्तने ह्रीं भूत्यै नमः दक्षिणस्तने महादेव्यै नमः महामारी स्वरूपिणी ध्वजदण्डदेवतायै नमः। सर्वाङ्गेषु ध्यानं कृत्वा तामग्निवर्णां तपः अर्जवन्तीं वैरोचनीं कर्मफले वियुक्तां दुर्गां देवीं शरणमहं प्रपद्ये हृदयहृदये नमः। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। अरुणनीभाङ्गामग्निकेशां करण्डं डमरुकधृतपादं खड्गहस्तां कपालम् अनलनयनागुणासनं पद्मपीठां निखिलभुवनमाता शीतला मारिवीडे महामारी स्वरूपिणी ध्वजदण्डदेवताभ्यो नमः। विद्यादेहाय नमः। सौम्यनेत्रेभ्यो नमः। वाक्यावाहनादि अवकुण्डनां संविधाय निरोधार्घ्यं कृत्वा देवी सर्वजगन्माता यावत् कुम्भे सुयोजनं तावत् त्वं प्रीतिभावेन स्तम्भेऽस्मिन् सन्निधि भव सुप्रीतो भव वरदो भव देवी प्रसीद प्रसीदेति विज्ञाप्य स्वागतार्घ्यं कृत्वा हृदयाय वामिन्यै नमः। शिरहे निरिन्यै स्वाहा शिखाय वदन्यै वहड कवचाय खड्गिन्यै हुं नेत्रे कृपाहाङ्गे ओहड अस्त्राय काम्भिन्यै फट ऐकत्वं विभाव्य संरक्ष्यावगुण्ड्य धेनुमुद्रां महामुद्रां ग्रहयित्वा योनिमुद्रामापथ्य पाद्यादमनार्घ्यानि कृत्वा स्नानादिपदाराणि विधाय गन्धपुष्पार्कतैरभ्यर्च्य आत्मविद्या शिवतत्त्वाधिपायि महामारी स्वरूपिणी ध्वजदण्डदेवताभ्यो नमः। पीठहक्त्यै नमः। दयाङ्गदेवताभ्यो नमः। प्रथमावर्णदेवतायै नमः। द्वितीयावर्णदेवताभ्यो नमः। तृतीयावर्णदेवताभ्यो नमः। चतुर्थावर्णदेवताभ्यो नमः। पञ्चमावर्णदेवताभ्यो नमः। पद्मासन पञ्चावर्णहिताय ध्वजदण्डदेवतायै नमः। अवाह्यावाहनादि योनिमुद्राः प्रदर्श्यार्घ्यं दत्त्वा धूपदीपनैवेद्यारात्रिकं दत्त्वा धूरसिधूर्वधूर्वन्तं भुवतयोऽस्मां भुवतितं धूर्वयं कुम्भे धूपमाग्रापयामि ध्वजदण्डे धूपमाग्रापयामि अमृतोपहारं नारिकेलपिण्डत्रयं कदलीफलदां मूलं च अमृतोपहारं निवेदयामि आत्मनीयं समर्पयामि। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते। पुष्पवान् प्रजावान् पशुमान् भवति। एवं वेद योपामायतनं वेद आयतनवान् भवति। मन्त्रपुष्पाञ्जलिं समर्पयामि। मूलमन्त्रम् ॐ ह्रीं श्रीं ह्रीं महामार्गी नमः इति मन्त्रेण गत्वा समर्प्य आवाहनं न जानामि न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरि। देवी गौरी जगन्माता जगदानन्दकारिणि कलाकर्ष प्रवृत्तोऽहम् अनुज्ञां देहि मे शिवे इत्यनुज्ञां प्रार्थ्य तिरस्करणीं विधाय प्रच्छन्नपटं विधाय नाडीं सन्धाय कलाकर्षणं कृत्वा दर्भमादाय। மேஸ்திரின்னா புடவை கொண்டா.